श्रीहरये नमः। अथ द्वितीयोऽध्यायः। श्रीशुक उवाच प्रलम्बबकचानूर तृणावर्तमहाशनैः मुष्टिकारिष्टद्विविध पूतना केशिधेनुकैः अन्यैश्च सुरभूपालैः बाणभौमादिभिर्युतः यदूनां कदनं चक्रे बलीमागधसंश्रयः ते पीडितान् विविशुः कुरु पञ्चालकेकयान् शाल्वान् विदर्भान् निषदान् विदेहान् कोसलानपि एकेतमनुरुन्दानाः ज्ञातयः पर्युपासते हतेषु षट्सु बालेषु देवक्या औग्रसेनिना सप्तमो वैष्णवं धाम यमनन्तं प्रचक्षते गर्भो बभूव देवक्याः हर्षशोकविवर्धनः भगवानपि विश्वात्मा विदित्वा कंसजम्भयं यदूनां निजनाथानां योगमायां समादिशत् गच्छ देवी व्रजं भद्रे गोपगोपिरलङ्कृतं रोहिणी वसुदेवस्य भार्यास्ते नन्दगोकुले अन्याश्च कंससंविघ्ना विवरेषु वसन्ति हि देवक्या जठरे गर्भं शेषाक्यं दाममामकं तत्सन्निकृष्य रोहिण्या उदरे सन्निवेशय अदाहमंशभागेन देवक्या पुत्रतां शुभे प्राप्स्यामि त्वं यशोदायां नन्दपत्न्यां भविष्यसि अर्चिष्यन्ति मनुष्यास्त्वां सर्वकामवरेश्वरी धूपोपहारबलिभिः सर्वकामवरप्रदां नामधेयानि कुर्वन्ति स्थानानि च नरा भुवि दुर्गेति भद्रकाळीति विजया वैष्णवीति च कुमुदा चण्डिका कृष्ण माधवी कन्यकेति च माया नारायणीशानि शारदेद्यम्बिकेति च गर्भसङ्कर्षणात्तं वै प्राहुः सङ्कर्षणं भुवि रामेति लोकरमणात् बलं बलवदुच्छ्रयात् सन्दिष्टैवं भगवता तथेत्योमिति तद्वचः प्रतिगृह्य परिक्रम्य गां गता तत्तथाकरोत् गर्भे प्रणीते देवक्यां रोहिणीं योगनिद्रया अहो विस्रंसितो गर्भ इति पौरा विचुक्रुषुः भगवानपि विश्वात्मा भक्तानामभयङ्करः आविवेशांशभागेन मन आनकदुन्दुभेः स बिभ्रत्पौरुषं धाम भ्राजमानो यथा रविः दुरासदोति दुर्दर्शो भूतानां सम्बभूवः ततो जगन्मङ्गलमच्युतांशं समाहितं शूरसुतेन देवी ददार सर्वात्मकमात्मभूतं काष्ठायता आनन्दकरं मनस्तः सा देवकी सर्वजगन्निवासभूता नितरां नरेजे भोजेन्द्रगेहेऽग्निशिखे वरुद्धा सरस्वती ज्ञानकले यथा सती तां वीक्ष्यकं सप्रभयाजितान्तरां विरोचयन्तीं भवनं शुचिस्मिताम् आहैष मे प्राणहरो हरिर्गुहां ध्रुवं श्रितो यन्न पुरेयमीदृशी किमद्य तस्मिन् करणीयमाशु मे यदर्थतन्त्रो न विहन्ति विक्रमं स्त्रिया स्वसुर्गुरुमत्यावधोऽयं यशश्रियं हन्त्यनुकालमायुः स एष जीवन् खलु सम्परेतो वर्तेत योऽत्यन्त नृशंसितेन देहे मृते तं मनुजाशपन्ति गन्ता तमोन्दं तनुमानिनो ध्रुवम् इति घोरदमाद्भावात् सन्निवृत्तः स्वयं प्रभुः आस्ते प्रतीक्षंस्तज्जन्म हरेर्वैराणबन्धकृत् आसीनः संविशंस्तिष्ठन् भुञ्जानः पर्यटन् महीं चिन्तयानो हृषीकेशम् अपश्यत्तन्मयं जगत् ब्रह्मा भवश्च तत्रैत्य
मुनिभिर्नारदादिभिः देवैः सानुचरैः साकं गेर्भिर्वृषणमैडयन् सत्यव्रतं सत्यपरं त्रिसत्यं सत्यस्य योनिं निहितं च सत्ये सत्यस्य सत्यमृतसत्यनेत्रं सत्यात्मकं त्वां शरणं प्रपन्नाः एकायनोऽसौ द्विफलस्त्रिमूलः चतुरशः पञ्चविधः षडात्मा सप्तत्व अष्टविटपो नवाक्षो दशच्छदि द्विकगो ह्यादिवृक्षः त्वमेक एवास्य सतप्रसूतिः त्वं सन्निधानं त्वम् अनुग्रहश्च त्वन्मायया संवृतचेतसस्त्वां पश्यन्ति नो न विपश्चितो ये बिभर्षिरूपाण्यवबोध आत्मा क्षेमाय लोकस्य चराचरस्य सत्वोपपन्नानि सुखावहानि सदामभद्राणि मुहुःकलानां त्वय्यम्बुजाक्षा किल सत्वदाम्नि समाधिना आवेशितचेतसैके त्वत्पादपोतेन महत्कृतेन कुर्वन्ति गोवत्सपदं भवाब्धिं स्वयं समुत्तीर्य सुदुस्तरं द्युमन् भवार्णवं भीममदभ्रसौहृदाः भवत्पदाम्बोरुहनावमत्र ते निधाय याता सदनुग्रहो भवान् येन्येरविन्दाक्षविमुक्तमानिनः त्वय्यस्तभावादविशुद्धबुद्धयः आरुह्य कृच्छ्रेण परं पदं ततः पतन्त्यधो नादृतयुष्मदङ्घ्रयः तथा न ते माधव तावका क्वचित् भ्रश्यन्ति मार्गात् त्वयि बद्धसौहृदाः त्वयाभिगुप्ता विचरन्ति निर्भया विनायकानीकपमूर्धसुप्रभो सत्वं विशुद्धं श्रयते भवान् स्थितौ शरीरिणां श्रेय उपायनं वपुः वेदक्रियायोगतपःसमाधिभिः तवार्हणं येन जनः समीहते सत्वं न चेद्धातरिधुं निजं भवेत् विज्ञानमज्ञानविधापमार्जनं गुणप्रकाशैरनुमीयते भवान् प्रकाशते यस्य च येन वा गुणः न नामरूपे गुणजन्मकर्मभिः निरूपितव्ये तव तस्य साक्षिणः मनोवचोभ्याम् अनुमेयवर्त्मनो देवक्रियायां प्रतियन्त्यतापिः शृण्वन् गृणन् संस्मरयंश्च चिन्तयन् नामानि रूपाणि च मङ्गलानि ते क्रियासु यस्त्वच्चरणारविन्दयोः आविष्टचेता न भवाय कल्पते दिष्ट्या हरेस्य भवतः पदो भुवो भारोपनीतस्तव जन्मनेशितुः दिष्ट्याङ्कितां त्वत्पदहैः सुशोभनैः द्रक्ष्यामगां द्यां च तवानुकम्पितां न ते भवस्येष भवस्य कारणं विना विनोदं बत तर्कयामहे भवो निरोधस्थितिरप्यविद्यया कृता यतस्त्वय्यभयाश्रयात्मनि मत्स्याश्वकच्छपनुसिंहवराहहंस राजन्यविप्रविबुधेषु कृतावतारः त्वं पासिनस्त्रिभुवनं च यथाधुनेश भारम्भुवो हरयदुत्तमवन्दनं ते दिष्ट्याम्बते कुक्षिगतः परः पुमान् अंशेन साक्षात् भगवान् भवायनः मा भूद्भयं भोजपतेर्मुमूर्षोः गोप्ता यदूनां भविता तवात्मजः श्रीशुक उवाच इत्यभिष्टूय पुरुषं यद्रूपमनिदं यथा ब्रह्मेशानौ पुरोधाय देवाः प्रतिययुर्दिवम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे गर्भगदविष्णोर्ब्रह्मादिकृतस्तुतिर्नाम द्वितीयोऽध्यायः। श्रीहरये नमः।